नमस्काराः सुहृदः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे भवतां स्वागतमस्ति। अद्य षट्त्रिंशदधिकद्विशततमः पाठः प्रारभ्यते। विगते पाठे यु मिश्रणामिश्रणयोः इति धातोः रूपाणि साधयित्वा सर्वेषु लकारेषु प्रदर्शितानि। ततः अग्रे अद्य रु शब्दे इति धातोः रूपाणि निरूप्यन्ते। रु धातुः शब्दे अर्थे वर्तते, शब्द विशेषे क्रन्दनात्मके। क्रन्दन्ति बालाः तत्र रुवन्ति इति प्रयोगः। रौति रुतः रुवन्ति। रु धातोः वर्तमान काल विशिष्ट क्रियायां वर्तमाने लट् इति लटि लटः स्थाने परस्मैपदे प्रथम पुरुषैकवचने टीपि रु ति अनुबन्धलोपे टिपः सार्वधातुक संज्ञायां कर्तरि शप् इति शपि शपो लुकि रुति इत्यत्र टिपि परे धातोः गुणः प्राप्तः। तं बाधित्वा उतो वृद्धिर्लुकि हलि इति सूत्रेण वृद्धिर्विधीयते पिति सार्वधातुक प्रत्यये हलादौ। किन्तु अत्र वृद्धिमपि बाधित्वा ईडागमो विकल्पेन विधीयते। ईडागम विधानार्थं दीर्घः वर्तते ईट्। ह्रस्वः इट् नास्ति। आर्धातुकस्य बलादेः इति यः इड् भवति, बलाद्यार्धातुकस्य स नास्ति, अयम् ईट् अस्ति। विधायकं सूत्रं किमस्ति? तुरुस्तु शम्यमः सार्वधातुके। पदद्वयं वर्तते सूत्रेऽस्मिन्। तुरुस्तु शम्यमः इति एकं पदं, पंचम एकवचनान्तं समाहारद्वन्द्वे, तस्मात् पंचम्याम् एकवचनं। तुश्च रुश्च स्तुश्च शमिश्च अम्च तेषां समाहारः। तुरुस्तु शम्यं तस्मात् तुरुस्तु शम्यमः। सार्वधातुके इति सप्तम एकवचनान्तं पदम्। अत्र अनुवृत्तयः सन्ति। कस्य अनुवृत्तिरस्ति? पूर्वं यत् गतं सूत्रं उतो वृद्धिर्लुकि हलि, तस्मात् सूत्रात् हलि इति पदम् अनुवर्तनीयम्। किञ्च भूस्वोस्तिङि इति सूत्रात् तिङि इति पदम् अनुवर्तनीयम्। सार्वधातुके इति पदं सप्तम एकवचनान्तम् अत्र वर्तते। सार्वधातुकं हल् इति द्वयमपि तिङः विशेषणं। सप्तम्यन्ततया विशेषणे तदन्त विधिं बाधित्वा तदादिविधिर्भवति। तदादिविध्यनन्तरम् एतेषां त्रयाणाम् अपि पदानां या सप्तमी विभक्तिः सा षष्ठ्यन्ततया विपरिणम्यते। तस्मादित्युत्तरस्य तुरु इत्यादेः परस्य कस्य तिङः ईट् आगमो भवति।
पंचमी निर्देशेन विधीयमानं यत् कार्यं तद् अव्यवहितस्य परस्य ज्ञेयम्। तु रुस्तु शम्यमः एतेभ्यः धातुभ्यः परस्य तिङः ईट् भवति, ईडागमो भवति विकल्पेन। वा इत्यपि पदम् अनुवर्तनीयं यङो वा इति सूत्रात्। हलि इति पदम् अनुवृत्तं, तिङि इति पदम् अनुवृत्तं, ईट् इत्यपि अनुवर्तनीयं। तस्मात् ब्रुव ईट् इति सूत्रात् वा इति अनुवर्तनीयम्। एवं चत्वारि पदानि अत्र अनुवर्तनीयानि सन्ति। अतः सूत्रस्य अर्थो भवति एभ्यः तु रु स्तु शमि अम् धातुभ्यः परस्य सार्वधातुकस्य हलादेश तिङः। सार्वधातुक संज्ञकः हलादिः यः तिङ् प्रत्ययः तस्य तिङ् प्रत्ययस्य ईट् ईडागमो विकल्पेन भवति। अवगतः अर्थः? तु धातोः परस्य, रु धातोः परस्य, स्तु धातोः परस्य, शम धातोः परस्य, अम धातोश्च परस्य सार्वधातुक संज्ञकस्य हलादेश तिङः ईडागमो विकल्पेन भवति। अत्र पीति इति पदं नानुवृत्तं। नाभ्यस्तस्याचि पीति सार्वधातुके इति सूत्रात् पीति इति पदम् अत्र नानुवृत्तम्। उतो वृद्धिर्लुकि हलि इत्यत्र यथा पीति इति पदम् अनुवृत्तं वृद्धिर्भवति कुत्र? हलादौ पीति सार्वधातुके। तथा अत्र पीति इति पदस्य अनुवृत्तिः नास्ति। पीति इति पदस्य अनुवृत्तिः अत्र नास्ति इति ज्ञापयितुम् एव भगवता सूत्रकारेण अत्र सार्वधातुके इति पदं पुनः उपन्यस्तम्। अन्यथा नाभ्यस्तस्याचि पीति सार्वधातुके तत्रापि वर्तते सार्वधातुके इति पदम्। ततः एव उतो वृद्धिर्लुकि हलि इति सूत्रे अनुवर्त्यते। किम् अनुवर्त्यते? पीति इति पदम् अपि सार्वधातुके इति पदम् अपि द्वयम् अपि पदं तत्र अनुवृत्तं। तथैव अत्रापि सार्वधातुके इति पदेन सह पीति इति पदस्यापि अनुवृत्तिः संभाव्येत। तां संभावनां निराकर्तुं भगवता सूत्रकारेण किं कृतम्? अत्र सार्वधातुके इति पदं पुनः उपन्यस्तं, न तु ततः अनुवृत्तम्। यदि ततः सार्वधातुके इति पदम् अनुवर्त्येत तर्हि तेन सहैव पीति इति पदस्यापि अनुवृत्तिः संभाव्येत, यथा अनुवृत्तिरस्ति उतो वृद्धिर्लुकि हलि इति सूत्रे। तां संभावनां निराकर्तुं ग्रंथकारेण शास्त्रकारेण भगवता पाणिनिना सार्वधातुके इति पदं पुनः कृतम्। अत्र अतः अस्य ईडागमस्य प्रवृत्तिः पीति अपि अपीति अपि उभयत्रापि भवति। अजादेर् न भवति किन्तु हलादेर् भवति। अतः सूत्रस्य अर्थः संजातः एभ्यः परस्य सार्वधातुकस्य हलादेश तिङः ईड् वा स्यात्। तदेव ग्रंथे उल्लिखितं यत् पूर्वसूत्रादेव सार्वधातुके इति पदं कुतो नानुवृत्तम्। अत्र पुनः सार्वधातुके इति पदं किमर्थं ग्रथितम् इति उच्यते। नाभ्यस्तस्य इत्यतोऽनुवृत्ति संभवे। संभवः अस्ति यत् नाभ्यस्तस्याच इति सूत्रात् सार्वधातुके इति पदस्य अनुवृत्तिः अत्र क्रियेत, परन्तु अनुवृत्तिम् अकृत्वा अत्र यत् सार्वधातुकग्रहणं कृतं तत् किमर्थम् उच्यते अपिदर्थम्। अर्थात् पीति इत्यस्य अनुवृत्तिं
वारयितुं। तेन अस्य सूत्रस्य प्रवृत्तिः यथा पीति भवति तथैव अपीति अपि भवति इति जानन्तु। अजादौ न भवति। तिपि भवति तसि भवति। अझेः झकारस्य अन्तादेशे अन्ति इत्यस्य न भवति। चिप् थ स्थ मिप् बस् मस् एतेषां सर्वेषां भवति। इति सूत्रानुसारं हलादौ प्रत्यये रूपद्वयं भविष्यति। ईडागम पक्षे प्रत्ययस्य हलादित्वा भावात् कुतो वृद्धिर्लुकि हलि इति वृद्धिर्न भविष्यति। वृद्धिर्भवति हलादौ प्रत्यये। ईडागमे कृते प्रत्ययः अजादिः भवति, अतः ईडागम पक्षे वृद्धिर्न भवति। ईडागमा भावे, ईडागमः विकल्पे नास्ति, अतः ईडागमा भावे उतो वृद्धिर्लुकि हलि इत्यनेन पीति पीति हलादौ सार्वधातुके वृद्धिर्भविष्यति। तेन अजादि प्रत्ययं विहाय हलादि प्रत्ययेषु पित्सु अपि अपित्सु अपि ईडागम पक्षे एकं रूपम्, ईडागमा भाव पक्षे च द्वितीयं रूपं, द्विविधं रूपं भवति। रु ति इत्यत्र हलादिः सार्वधातुकः तिङ् वर्तते, ति तस्य भवति ईडागमः। ईडागमे कृते रु ईति ईति इति रूपं जातम्। इदानीं प्रत्ययः अस्ति ईति, सः अजादिः अस्ति, अतः हलादित्वा भावात् उतो वृद्धिर्लुकि हलि इति सूत्रं न प्रवर्तते, वृद्धिर्न भवति, अपितु तिपि सिपि मिपि परे गुणो भवति। धातोः उकारस्य सार्वधातुकार्धातुकयोः इति गुणे ओकारे रो इति ओकारस्य अवादेशे रवीति इति रूपं सिद्धम्। एवं मध्यम पुरुषैकवचने ईडागम पक्षे रवीषि सेह सकारस्य षत्वं भविष्यति। उत्तम पुरुषैकवचने निपः ईडागमे रवीमि इति ईडागम पक्षे रूपाणि। ईडागमा भाव पक्षे तिपि सिपि मिपि त्रिषु अपि पित्सु वृद्धिर्भविष्यति गुणं बाधित्वा, अतः प्रथम पुरुषैकवचने रौति, मध्यम पुरुषैकवचने रौषि, उत्तम पुरुषैकवचने रौमि। अन्येषु प्रत्ययेषु ईडागम पक्षे प्रत्ययस्य ङित्वात् गुणो न भविष्यति। अवगम्यते? तसादिषु प्रत्ययेषु प्रत्ययानां ङित्वात् धातोः गुणो न भविष्यति। ईडागमे कृते प्रत्ययः अजादिः सञ्जातः, तस्मिन् प्रत्यये परे धातोः उकारस्य यणं बाधित्वा उभङ्गादेशो भवति। तेन प्रथम पुरुष द्विवचने तसि ईडागम पक्षे रूपं रुवीतः, ईडागमा भावे रुतः। बहुवचने झेः झस्य अन्तादेशे सः प्रत्ययः अजादिरस्ति, अतः तत्र ईडागमो नास्ति। अन्तेः ङित्वात् गुणाभावे उकारस्य उवङि एकमेव रूपं रुबन्ति। मध्यम पुरुष द्विवचने थसि ईडागम पक्षे रुवीथः, ईडागमा भावे रुथः। बहुवचने रुवीथ रुथ। उत्तम पुरुषे द्विवचने वसि ईडागम पक्षे रुवीवः, ईडागमा भावे रुवः। बहुवचने रुवीमः रुमः। एवं लटि सर्वाणि रूपाणि साधयित्वा दर्शितानि। सर्वाणि रूपाणि एकवारं वक्तव्यानि। रवीति रौति, रुवीतः रुतः रुवन्ति। रवीषि रौषि, रुवीथः रुथः रुथः। रुवीथ रुथ। रवीमि रौमि, रुवीवः रुवः रुवीमः रुमः। अंतिम विहाय, अंति प्रत्ययम् अतिरिच्य
अन्येषु सर्वेषु प्रत्ययेषु रूपद्वयम्। लिटि लकारे तु यथा पूर्वं प्रक्रिया वर्तते, अत्र कश्चन विशेषो नास्ति। अतः यथा यु धातोः तथैव रु धातोः अपि रूपाणि रुराव रुरुवतुः रुरुवुः रुरविथ रुरुवथुः रुरुव रुराव रुरव रुरुविव रुरुविम। अयं धातुरपि सेट् वर्तते। ऊदृढि दन्तैर्यौति रु। अतः लिटि लकारेपि क्रादिनियमेन इडागमो नास्ति। आर्धातुकस्य बलादेः इत्यनेनैव नित्यम् इट् सिद्धः। लुटि लकारे तासः इडागमे धातोः उकारस्य गुणे अवादेशे रविता रवितारौ रवितारः रवितासि रवितास्थः रवितास्थ रवितास्मि रवितास्वः रवितास्मः। लिटि रविष्यति रविष्यतः रविष्यन्ति रविष्यसि रविष्यतः रविष्यथ रविष्यामि रविष्यावः रविष्यामः। लोटि लड्बत् प्रथम पुरुषैकवचने चत्वारि रूपाणि भविष्यन्ति। तातंगादेश पक्षे द्वे रूपे, तातंगादेशाभावे द्वे रूपे, ईडागम पक्षे एकम ईडागमाभावे द्वितीयम्। एना प्रथम पुरुषैकवचने कानि तानि चत्वारि रूपाणि रवीतु रौतु तातंगादेशाभावे, तातंग पक्षे रुवीतात् रुतात्। इदमत्र ध्येयं तातंगादेशाभाव पक्षे ईडागमे धातोः गुणो भवति, उकारस्य ओकारः अवादेशो भवति। तातंगादेश पक्षे तातंगः ङित्वात् गुणो न भवति, अपितु उबंगादेशो भवति उकारस्य। चत्वारि रूपाणि। द्विवचने रूपद्वयम् ईडागम पक्षे रुवीतम ईडागमा रुवीताम, मध्यम पुरुष प्रथम पुरुष द्विवचनम् अस्ति, ताम् अस्ति। रुवीताम रुताम। बहुवचने एकमेव रुवन्तु, अत्र तु ईट् नास्ति। मध्यम पुरुषैकवचने चत्वारि रूपाणि कानि? तातंगादेश पक्षे रुवीतात् रुतात्, तातंगादेशाभावे रुवीः रुहि। अत्र हि अपित् वर्तते, अतः हेः अपित्वात् अपित्वेन ङित्वात् गुणो न भवति। तौ तु गुणो भवति पित्वात्, हौ गुणो न भवति अपित्वात्। अतः उभङ्गादेशे किं रूपं जायते? रुवीः ईडागमाभावे रुहि। तातंगादेश पक्षे रूपाणि उक्तानि एव। अग्रे द्विवचने ईट् पक्षे रुवीतम् ईडागमाभावे रुतम्। एवमेव बहुवचने रुवीत रुत। उत्तम पुरुषे त्रिष्वपि वचनेषु आडागमो भवति। आडागमेन प्रत्ययः अजादिर्भवति, अतः हलादित्वाभावात् ईडागम प्रसंगो नास्ति। किंच आटः पित्वात् प्रत्ययः पित् भवति, अतः त्रिष्वपि प्रत्ययेषु धातोः उकारस्य गुणः ओकारः अवादेशश्च भवति। अतः रवाणि रवाव रवाम इति रूपाणि भवन्ति। एकवारं सर्वाण्यपि रूपाणि वक्तव्यानि। रवितु रौतु, रुवीतात् रुतात्, रुवीतां रुतां, रुवन्तु। मध्यम पुरुषे रुवीतात् रुतात्, रुवीः रुहि, रुवीतं रुवीत, रुवीतं रुतं,
रुवीत रुत रवाणी रवाव रवाम लुटी लकार एवमेव लङि लकारे अपि इडागम पक्षे एकम रूपम इडागमा भावे टिपि सिपि मिपि धातोः वृद्धिः अन्येषु न वृद्धिः नापि गुणः अपितु अजादौ प्रत्यये उभङ्गादेशः हलादौ इदभाव पक्षे हलादौ तथैव धातु रूपं तिष्ठति तेन रूपाणि भवन्ति इडागम पक्षे प्रथम पुरुषैक वचने टिपि परे किं रूपं भविष्यति अरवीत् इडागम पक्षे हलादित्वा भावात् वृद्धिर्न भवति गुणो भवति अवादेशो भवति अरवीत् इडागमा भावे वृद्धिर्भवति अतः अरौत् अरवीत् अरौत् अरुवीताम् अरुताम् अरुवन् मध्यम पुरुषैक वचने इडागम पक्षे अरवीः इडागमा भावे अरौः अग्रे अरुवीतम् अरुतम् अरुवीत अरुत उत्तम पुरुषे एक वचने अरवम् मिपः अमि अजादिः अस्ति हलादित्वा भावात् न ईडागमः नापि वृद्धिः अपितु गुणो भवति अवादेशे अरवम् द्विवचने ईडागम पक्षे अरुवीव ईडागमा भावे अरुव बहुवचने अरुवीम अरुम एकवारं सर्वाणि रूपाणि संहत्य वक्तव्यानि अरवीत् अरौत् अरुवीताम् अरुताम् अरुवन् अरवीः अरौः अरुवीतम् अरुतम् अरुवीत अरुत अरवम् अरुवीव अरुव अरुवीम अरुम एवं लङि रूपाणि उक्तानि विधिलिङि यासु डागमे सर्वोऽपि प्रत्ययः हलादिः अस्ति अतः सर्वेषां प्रत्ययानां विकल्पेन ईडागमो भवति ईडागम पक्षे सर्वेषु प्रत्ययेषु एकं रूपम् एकविधं रूपं ईडागमा भावे अन्यविधं रूपं प्रथमम् ईडागम पक्षे रूपाणि वक्तव्यानि यासुटः ङित्वात् धातोः गुणो न भवति वृद्धिरपि न भवति अपितु अजादौ प्रत्यये परतः उभङ्गादेशो भवति तेन ईडागम पक्षे रूपाणि रुवीयात् रुवीयातां रुवीयुः रुवीयाः रुवीयातं रुवीयात रुवीयां रुवीयाव रुवीयाम ईडागमा भाव पक्षे रुयात् रुयातां रुयुः रुयाः रुयातं रुयात रुयां रुयाव रुयाम आशीर्लिङ्गि द्विविधानि अपि रूपाणि उक्तानि विधिलिङ्गि उक्तानि इदानीम् आशीर्लिङ्गि रूपाणि वक्तव्यानि आशीर्लिङ्गि तु एकविधम् एव रूपं भवति आर्धातुर्लिङ्ग् वर्तते अतः अत्र ईडागमस्य प्रसङ्गो नास्ति अकृत् सार्वधातुकयोर् दीर्घः इत्यनेन धातोः उकारस्य दीर्घो भवति अत्र सकारस्य लोपो न भवति लिङ्गः सलोपो अनन्त्यस्य इत्यनेन अतः तासादिषु तामादिषु तशादिषु तशादीनाम् आगमेषु तामादिषु सकारः श्रूयते यत्र तकारथकारयोः सुट् अस्ति स सकारः श्रूयते रूपाणि भवन्ति
रूयात् रूयास्ताम रूयासुः रूयासि रूयाः रूयास्तम रूयास्त रूयासम रूयास्व रूयास्म। धातुः शेट् वर्तते, अतः लुङि लकारे शुचः इडागमे धातोः उकारस्य वृद्धौ शुचि वृद्धिः परस्मैपदेषु इति सूत्रेण उकारस्य औकारे आवादेशे तेः इकारस्य लोपे अप्रिक्तकारस्य ईडागमे ईट ईट इति सलोपे ह्रस्व इकारस्य दीर्घ इकारस्य उभयोः सवर्णदीर्घे रूपं भवति। अरावीत् अराविष्टाम अराविषु अरावीः अराविष्टम अराविष्ट अराविषम अराविश्व अराविष्मा। लिङि लकारे स्यो प्रत्ययस्य इडागमे धातोर्गुणे ओकारस्य अवादेशे सकारस्य प्रत्ययावयवस्य षत्वे रूपाणि भवन्ति। अरविष्यत् अरविष्यताम् अरविष्यन् अरविष्यः अरविष्यतम् अरविष्यत अरविष्यम् अरविष्याव अरविष्याम। अत्र पदकृत्यं दर्शितम् अस्ति, तद् वक्तव्यम्। रवीति रौति लटि लकारे प्रथम पुरुषे एकवचने रूपद्वयं, रुवितः रुतः प्रथम पुरुषे द्विवचने रूपद्वयं। हलादेः किम् अयम् ईडागमः हलादेः सार्वधातुकस्य भवति, न तु अजादेः। तेन रुवन्ति इत्यत्र अन्तेः ईडागमो न भवति। तिङः किम् भूसुवोस्तिङि इति सूत्रात् तिङि इति पदम् अनुवृत्तम्, अतः तिङः अयम् ईडागमो विहितः। तिङः इति वचनस्य का आवश्यकता? सार्वधातुक संज्ञकः प्रत्ययः तिङ् भवत्येव। धातोः परः यः सार्वधातुक प्रत्ययः सः कः? तिङ् भविष्यति, अतः तस्यैव ईडागमो भविष्यति। हलादेः किम् इत्यस्य तु पदकृत्यं दत्तं, रुवन्ति इत्यत्र अन्तेः ईडागमो मा भूत्। अग्रे तिङः इत्यपि पदम् अस्ति, तिङः इति किम्? भूसुवोस्तिङि इति सूत्रात् तिङि इति पदम् अनुवृत्तं, षष्ठ्यन्ततया विभक्ति विपरिणामे तिङः ईडागमो विहितः। तत्र प्रश्नः, तिङः इति वचनस्य का आवश्यकता? धातोः परः हलादिः सार्वधातुकः तु तिङ् एव भविष्यति, अतः तिङः एव ईडागमो भविष्यति। तिङः इति कथनस्य आवश्यकता का वर्तते? तत्र समाहितं शाम्यति। यदि तिङः इति पदं न उक्तं स्यात् तर्हि शाम्यति इत्यत्र शम धातोः परस्य श्यनः षित्वात् सार्वधातुक संज्ञायां तस्य हलादित्वाच्च तस्यापि ईडागमः प्रसज्येत। तत्र शनः ईडागम वारणार्थं तिङः इति वक्तव्यम्। तिङि इत्युक्ते शन तिङ् नास्ति, अतः सार्वधातुकत्वेपि हलादित्वेपि तस्य ईडागमो न भवति। अग्रे प्रश्नः अस्ति, सार्वधातुके किम्? सार्वधातुके इति पदं किमर्थम्? यदि सार्वधातुके इति पदं नोच्येत तर्हि आशिषि लिङि आर्धातुक लकारे अपि यासुडागम विशिष्टस्य तिवादेः हलादित्वात् तस्यापि ईडागम प्रसंगः स्यात्। अतः तत्र आशीर्लिङि यासुडागम विशिष्ट तिङः ईडागमं वारयितुम् उक्तं सार्वधातुके, तेन विधिलिङि भवति, सार्वधातुके आशीर्लिङि न भवति ईडागमः। अतः आशिषि रूयात् इत्येव एकं रूपं। विध्यादौ तु रूयात् रुवीयात्, तत्र सार्वधातुकत्वात् हलादित्वाच्च तिङः ईडागम विकल्पेन ईडागम पक्षे रुवीयात् इति रूपम्, ईडागमाभावे रूयात् इत्यादि रूपम्। अग्रे उक्तम् अरावीत् लुङि लकारे अरविष्यत् लिङि लकारे। अत्रैव पाठविरामो भवतु। ओम शान्ति शान्ति।